अस्य श्रीहनुमत्कवचस्तोत्रमहामन्त्रस्य वसिष्ठ ऋषिः, अनुष्टुप् छन्दः, श्रीहनुमान् देवता, मारुतात्मज इति बीजम्, अञ्जना सूनुरिति शक्तिः, वायुपुत्र इति कीलकम्, हनुमत्प्रसादसिद्ध्यर्थे जपे विनियोगः। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उद्यदादित्यसङ्कासम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम्। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने। पादौ वायुसुतः पातु रामदूतस्तदङ्गुलीः गुल्फौ हरीश्वरः पातु जङ्घे चार्णवलङ्घनः। जानुनी मारुतिः पातु ऊरू पात्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः। आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु हृद्गेही हृदयं च महाबलः। वक्षो वालायुधः पातु स्तनौ चामितविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहू सुग्रीवमन्त्रकृत्। करावक्षजयी पातु हनुमांश्च तदङ्गुलीः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धौ मतिमतां वरः। कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्तृप्रवणो नेत्रे देवगणस्तुतः। ब्रह्मास्त्रसन्मानकरो भ्रुवौ मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु। शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकळेबरम्। मामह्नि पातु सर्वज्ञः पातु रात्रौ महायसाः विवस्वदं ते वासी च सन्ध्ययोः पातु सर्वदा। ब्रह्मादिदेवता दत्तवरः पातु निरन्तरं य इदं कवचं नित्यं पठेच्च शृणुयान्नरः। दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः। स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम्। इति निगदितवाक्यवृत्ततुभ्यं सकलमपि स्वयमाञ्जनेयवृत्तम् अपि निजजनरक्षणैकदीक्षो वसगतदीयमहामनुप्रभावः। इति श्रीहनुमत्कवचम्।